श्रीगङ्गासप्तमी स्तोत्रम्। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्येहस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाः साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां बाते तिष्ये तारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्येहस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाः साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां बाते तिष्ये तारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्येहस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां। गतैनाः साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः कापरां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेऽत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाः साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः कापरां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेऽत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाः साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः कापरां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य। कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयो दाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयो दाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयो दाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुस्संस्त्वां संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुः शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे। जगन्मतिक्षालके भूष्णुः संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे। तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी। पिता कः का परां वाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं। गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता। गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा। भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी पिता कः का परां बाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत् या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी पिता कः का परां बाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत् या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी पिता कः का परां बाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं गायत्तारिणि ते दृष्ट्या च्यवेत्को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः यो वैरिः कामसंज्ञो मे। पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी पिता कः का परां बाते तिष्येतारः परश्च कः। गङ्गे दर्शयते रूपं मुक्तिदं मुनिचिन्तितं गायत्तारिणि ते दृष्ट्या च्यवेत् को निजरूपतः। गङ्गे त्रेधाघहन्त्री ते कीर्तिर्दिक्षु विस्तृता गेया योगिमुनिध्येया सदा त्वं गङ्ग आधिहे। तिष्ये हस्तरणं मातर वरिष्ठे बत नान्यतः। यो वैरिः कामसंज्ञो मे पाह्यतो रोषहेतुतः। ब्रूते कृत्स्नश्रुतं त्रात्री पीयोदाबात्मिकेति यत्। या तृष्णया मतिर्भृष्टा भ्योद्भ्यो बालः पुनातु ताम्। द्योत उत्कृष्ट एवास्तु विष्णुजे पिहितान्तरे जगन्मतिक्षालके भूष्णुस्संस्त्वां शान्तिदेर्थये। नास्मत्तारक एवान्यो लोके वाचो मृषा न मे। नान्तोऽनन्तेऽत्र मेघस्य कं ब्रूयां ज्ञानदेत्र तु। शत्रून् दमय मे देवी सकलानमृतप्रदे तैर्हि दान्तो विमुक्तः स्यां गतैनाह साध्व्यसंशयः। रक्ष यद्यपि पापोऽहं छन्दोर्चे गविजाह्नवी पिता कः का परां बाते तिष्येतारः परश्च कः। इति श्रीगङ्गासप्तमी स्तोत्रं सम्पूर्णम्।